Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Gopala Vimshati. It is a 20-verse hymns by Swami Desikan, offers deep spiritual connection, fulfilling desires, granting wealth and providing liberation by focusing on Lord Krishna's charming childhood and divine acts, fostering love and experiencing his protective grace, leading to inner peace and divine blessings. Mahase Mahitaya Maulina विनते नाञ्जलि मञ्जनत्विषे कलयामि विमुग्धवल्लवी वलया भाषित मञ्जुवेणवे महसे महिताय मौलिना विनते नाञ्जलि मञ्जनत्विषे कलयामि विमुग्धवल्लवी वलया भाषित मञ्जुवेणवे महसे महिताय मौलिना विनतेनाञ्जलिमञ्जनत्विषे कलयामि विमुग्धवल्लवी वलया भाषितमञ्जुवेणवे जयतु ललितवृत्तिं शिक्षितो वल्लवीनां शिथिलवलय सिञ्जा शीतलैर्हस्ततालैः अखिल भुवन रक्षा गोपवेशस्य विष्णो अधरमणि सुधाया मंसवान् वंसनालः जयतु ललितवृत्तिं शिक्षितो वल्लवीनां शिथिलवलय सिञ्जा शीतलैर्हस्ततालैः अखिल भुवन रक्षा गोपवेशस्य विष्णो अधरमणि सुधाया मंसवान् वंसनालः जयतु ललितवृत्तिं शिक्षितो वल्लवीनां शिथिलवलयसिञ्जा शीतलैर्हस्ततालैः अखिलभुवनरक्षा गोपवेशस्य विष्णो अधरमणिसुधाया मंसवान् वंसनालः चित्राकल्पः श्रवसि कलयल्लाङ्गली कर्णपूरं ब्रह्मोत्तंस स्फुरितचिकुरो बन्धुजीवं ददानः गुञ्जा बद्धामुरसि ललितां धारयन् हारयष्टिं गोपस्त्रीणां जयति कितवः कोऽपि कौमारहारी चित्राकल्पः श्रवसि कलयल्लाङ्गली कर्णपूरं ब्रह्मोत्तंस स्फुरितचिकुरो बन्धुजीवं ददानः गुञ्जा बद्धामुरसि ललितां धारयन् हारयष्टिं गोपस्त्रीणां जयति कितवः कोऽपि कौमारहारी चित्राकल्पः श्रवसि कलयल्लाङ्गली कर्णपूरं ब्रह्मोत्तंस स्फुरितचिकुरो बन्धुजीवं ददानः गुञ्जाबद्धामुरसि ललितां धारयन् हारयष्टिं गोपस्त्रीणां जयति कितवः कोऽपि कौमारहारी लीलायष्टिं करकिसलये दक्षिणे न्यस्तधन्या मंसे देव्याः पुलक
रुचिरे सन्निविष्टान्य बाहुः मेघश्यामो जयति ललितो मेखला दत्त वेणुर्गुञ्जापीड स्फुरित चिकुरो गोपकन्या भुजङ्गः लीलायष्टिं करकिसलये दक्षिणे न्यस्तधन्या मंसे देव्याः पुलकरुचिरे सन्निविष्टान्य बाहुः मेघश्यामो जयति ललितो मेखला दत्त वेणुर्गुञ्जापीड स्फुरित चिकुरो गोपकन्या भुजङ्गः लीलायष्टिं करकिसलये दक्षिणे न्यस्तधन्या मंसे देव्याः पुलकरुचिरे सन्निविष्टान्यबाहुः मेघश्यामो जयति ललितो मेखला दत्तवेणुर्गुञ्जापीड स्फुरितचिकुरो गोपकन्या भुजङ्गः प्रत्यालीड स्थितिम् अधिगतां प्राप्त गाढाङ्कपालीं पश्चादीशन्मिलित नयनां प्रेयसीं प्रेक्षमाणः भस्त्रा यन्त्र प्रणिहित करो भक्त जीवातु रव्यात् वारी क्रीडा निबिड वसनो वल्लवी वल्लभो नः प्रत्यालीड स्थितिम् अधिगतां प्राप्त गाढाङ्कपालीं पश्चादीशन्मिलित नयनां प्रेयसीं प्रेक्षमाणः भस्त्रा यन्त्र प्रणिहित करो भक्त जीवातु रव्यात् वारी क्रीडा निबिड वसनो वल्लवी वल्लभो नः प्रत्यालीड स्थितिम् अधिगतां प्राप्त गाढाङ्कपालीं पश्चादीशन्मिलितनयनां प्रेयसीं प्रेक्षमाणः भस्त्रायन्त्रप्रणिहितकरो भक्तजीवातुरव्यात् वारी क्रीडा निबिडवसनो वल्लवी वल्लभो नः वासो हृत्वा दिनकर सुता सन्निधौ वल्लवीनां लीलास्मेरो जयति ललिता मास्थितः कुन्द साकां सव्रीडाभिस्तदनु वसने ताभिरभ्यर्ध्य माने कामी कश्चित्कर कमल योरञ्जलिं याचमानः वासो हृत्वा दिनकर सुता सन्निधौ वल्लवीनां लीलास्मेरो जयति ललिता मास्थितः कुन्द साकां सव्रीडाभिस्तदनु वसने ताभिरभ्यर्ध्य माने कामी कश्चित्कर कमल योरञ्जलिं याचमानः वासो हृत्वा
स्वादिनकरसुता सन्निधौ वल्लवीनां लीलास्मेरो जयति ललिता मास्तितः कुन्दशाखां सव्रीडाभिस्तदनुवसने ताभिरप्यद्यमाने कामी कश्चित् करकमलयोरञ्जलिं याचमानः इत्यनन्य मनसा विनिर्मितां वेङ्कटेश कविना स्तुतिं पठन् दिव्य वेणु रसिकं समीक्षते दैवतं किमपि यौवत प्रियम् इत्यनन्य मनसा विनिर्मितां वेङ्कटेश कविना स्तुतिं पठन् दिव्य वेणु रसिकं समीक्षते दैवतं किमपि यौवत प्रियम् इत्यनन्यमनसा विनिर्मितां वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवत प्रियम् इति श्रीवेदान्तदेशिककृतं गोपालविंशतिस्तोत्रं सम्पूर्णम् इति श्रीवेदान्तदेशिककृतं गोपालविंशतिस्तोत्रं सम्पूर्णम् यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare
hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.